वन्यः मङ्गलं कुर्मः यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः श्रिये चामृताय च। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तत् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यं ग्रन्थं पठन्तः स्मः। गते पाठे तावत् स्वर्गवर्गस्य उपसंहृतिः जाता। प्रथमकाण्डस्य स्वर्गवर्गस्य अन्तिमः श्लोकः सप्ततितमः च पाठः अस्माकं क्रमे सम्पन्नः। तत्र चत्वारि किन्नरस्य नामानि वयं पठितवन्तः। स्यात् किन्नरः किं पुरुषः तुरङ्गवदनो मयुः विधिर्नाशेवधिः भेदाः पद्मशङ्खादयो निधेः। चत्वारि किन्नरस्य नामानि अस्मिन् पद्ये, द्वे सामान्यनिधेः नामनि किञ्च निधिविशेषस्य प्रत्येकं तत्र भेदनामानि पठितानि। पद्मशङ्ख आदयः निधेः भेदविशेषाः एते भवन्ति इति। इदानीम् अस्माकं क्रमे तत्र अमरकोशस्य प्रथमकाण्डस्य द्वितीयवर्गस्य आरम्भः भवति। तत्र आकाशस्य षोडश नामानि इदानीं पठनीयानि सन्ति। तत्र अग्रे पद्यमस्ति। द्यो दिवौ द्वे स्त्रियामभ्रं व्योमपुष्करमम्बरम्। हा। द्यो दिवौ द्वे स्त्रियामभ्रं व्योमपुष्करमम्बरम् नभोऽन्तरीक्षं गगनम् अनन्तः अनन्तं सुरवर्त्मखम्। एकक्षणं, मया पाठः सम्यक् न लिखितः इति भाति। सुरवर्त्म न सम्यक् अस्ति। सम्यक् सुरवर्त्मन् इति नकारान्तः शब्दः भवति खलु, अतः सः अस्ति। आम्। एतानि नामानि पठामः। यद्यपि अग्रेपि अस्ति वियद्विष्णुपदं वा तु पुंस्याकाशविहायसि, तथापि अद्य यावत् सम्भवं पठामः। आयान्तु व्याख्यानं प्रति। किं कथयति? आम्, पश्यन्तु अत्र द्यो अपि च दिव् अनयोः व्याख्यानं न उक्तवान् अस्ति प्रकृते। साक्षात् अभ्रशब्दात् आरम्भं कुर्वन् अस्ति अ, व्याख्याता। किमर्थम् इति चेत् द्योशब्दः अपि च दिवशब्दः अस्माभिः स्वर्गवर्गे पठितः। तत्र भवन्तः श्लोकं स्मरेयुः। स्वरव्ययं स्वर्गनाक त्रिदशालयाः सुरलोकोऽद्यो दिवो द्वे स्त्रियां क्लीबे त्रिविष्टपम् इति भवन्तः स्मरेयुः। तत्र अ, द्योतन्ते अस्याम् इति द्यौः गोवत् रूपाणि भवन्ति। द्युतधातोः डो प्रत्ययादिकं कृत्वा द्यो शब्दः तत्र साधितः आसीत्। एवमेव दिवधातोः दिवशब्दः अपि साधितः आसीत्। अतः द्योशब्दस्य दिवशब्दस्य च व्युत्पत्तिः अस्माभिः स्वर्गवर्गे दृष्टा अस्ति इति कारणादेव अत्रापि ग्रन्थकारः अधुना व्युत्पत्तिं न वदन् अस्ति इति अत्र विशेषः स्मर्तव्यः। नाम अनयोः व्युत्पत्तिकथनं विस्मृतवान् इति नास्ति। तत्र स्वर्गार्थे एतौ शब्दौ पठितौ, अत्र आकाशार्थे एतौ शब्दौ स्तः। एवम् अत्र बोधः प्राप्तव्यः। स्त्रीलिङ्गे एव एतत् शब्दद्वयं भवति। अभ्रं व्योम पुष्करम् अम्बरं नभः अन्तरिक्षं गगनम् अनन्तं सुरवर्त्मखम् एतानि सर्वाणि अपि अग्रे नपुंसकलिङ्गे सन्ति। वियद् विष्णुपदं वातु एतद् विकल्पेन अस्ति। पुंसि आकाश विहायसि, वातु पुंसि आकाश विहायसि।
विकल्पेनापि अग्रे लिङ्गव्यवस्था अत्र वक्ष्यते। तत्र यद्यपि प्रथम पङ्क्तौ वियत् विष्णुपदम् एतावत्पर्यन्तं नपुंसकलिङ्गे सन्ति एतत्। आकाशं विहाय एतत् पुल्लिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति। आकाशशब्दः विहाय शब्दः, विहायस च शब्दः यः अस्ति, पुल्लिङ्गे अपि नपुंसकलिङ्गे अपि भवति इति भावः। वातु पुंसि भवतु। तर्हि अभ्रशब्दस्य विषये पश्यामः। किं कथयति? न बिभर्ति किञ्चित् इति अस्ति खलु। किं कथयति? मूलविभुयादित्वात् कः इति। तर्हि न भ्रिय धातुः अस्ति खलु, सः अपि धारणार्थकः भरणार्थकः अस्ति, एवं खलु। भ्रिय भरणे साक्षात् अर्थः कः तस्य, एकवारं पश्यामः। पोषणार्थः तु नास्ति खलु। भरणार्थकः, धारणपोषणयोः अपि अर्थयोः अपि अस्ति। पश्यन्तु, भरणार्थकः भौवादिकः, जौहोत्यादिकः धारणपोषणयोः। तर्हि पश्यन्तु, अत्र वस्तुतधातुनिर्देशम् एषः न कृतवान्, परन्तु तत्र टीकान्तरं पाठभेदान्तरम् अहं पश्यन्नस्मि। सः अपि दोषेण लिखितवान् अस्ति। मम सविधे एका टीका अस्ति, तत्र सः लिखति बुधाय धारणपोषणयोः, तथा न सम्भवति, सः दोषः अस्ति। धा धातोः तु अत्र विषयः एव नास्ति। भ्रिय धातुः जौहोत्यादिकः धारणपोषणार्थकः अत्र अस्ति। आकाशं किमपि न धारयति, न च किमपि पोषयति। कुतः? तत्तु आकाररहितः अस्ति खलु आकाशः। अतः यत्किमपि स्थापयामः तदा अधः एव पतति, अत्र भूलोके तु ग्रेविटी कारणात्। तादृशी विवक्षा स्यात् वा चिन्तनीय। मूलविबुधादित्वात् कः वार्तिकम् अस्ति एतत्, एतेन क प्रत्ययः भवति। न भ्री क, क एतस्य अ अवशिष्यते। कित्वात् गुणः न भवति, यण तु भवति। अभ्र अभ्र इति रूपं सिद्धं भवति। यद्वा नाम अन्यः प्रकारः अपि उक्तः। आपो भ्रश्यन्ति अस्मात् इति अस्ति। तर्हि तत्र अन्येभ्यो दृश्यते इति डः। आपः नाम जलानि, जलम्। भ्रश्यन्ति अस्मात्, आपः अप् शब्दः अस्ति खलु तत्र। आपः इत्यत्र आपः इति नित्यबहुवचनान्तः अप् इति च शब्दः वर्तते। तथा चेत् अप् भ्रश् धातुः डप् प्रत्ययः, डित्वात् टेर् लोपः। भ्रश् मध्ये टी भागः कः अस्ति? अश्, तस्य लोपः भवति। अप् भ्रश् पकारस्य जष्ट्वेन बकारः भवति, अभ्रश्। पाठभेदे क्षन्तव्यम्, अभ्र नाम बकारः एकः अतिरिक्तः श्रोष्यते इत्यपि अस्ति। तादृशः अपि पाठः अस्ति। क्षणमेकम्। एषः भ्रंशु धातुः तु विश्रुतः, परन्तु केवलः भ्रश धातुः द्रष्टव्यः अस्ति। भ्रंश धातुः तु अस्ति प्रसिद्धः, भ्रंशु अवस्रंसने, भ्रंशु अधः पतने। तथा चेत् तस्य नलोपः द्रष्टव्यः। तर्हि अनिदिताम् इत्यादि सूत्रद्वारा वा अथवा नलोपः द्रष्टव्यः, यदि भ्रंश इत्येव धातुः अस्ति। भ्रश्यन्ति इति उक्तवान् खलु एषः।
तर्हि एकक्षणं भ्रश्यन्ति। दैवादिकः दैवादिकः तु स्यात् सत्यं। भ्रश्यति भ्रश्यतः भ्रश्यन्ति। तर्हि तदेव पश्यन्तु अनिदितां हल उपधायाः इति। परन्तु अत्र अस्माभिः डप् प्रत्ययः कृतः अस्ति। डप् प्रत्यये परतः नलोपः चिन्तनीयः। यतः किं कथयति पश्यन्तु। अनिदिताम् अङ्गानां हलन्तानाम् उपधाय नकारस्य लोपो भवति क्ङिति प्रत्यये परतः। अत्र तु डप् प्रत्ययः अस्ति। डप् प्रत्ययः कितवा ङितवा कथं स्यात् एषः विषयः चिन्तनीयः। अपि च एवं व्युत्पत्तौ मध्ये बकारः अपि आगच्छति खलु। अप् इति मूलशब्दः यः उपपदभूतः अस्ति तस्य बकारः तु कथञ्चिदपि लोपयितुं न शक्यते। तस्य तु बकारः भविष्यति। अतः पाठभेदे बकारः अपि मध्ये श्रूयते। त्रिभ्रंशु भ्रंशु धातुः कस्मिन् अर्थे अधुना दृष्टः। आम्, तत्र अधः पतने नाम जलं यस्मात् अधः पतति अतः कृत्वा एतद् अभ्रं भवति इति अत्र भावः। सम्यक्। अग्रे बहुविधरीत्या अत्र व्युत्पत्तयः उच्यमानाः सन्ति। अन्येभ्यो वितिडः इति तु दृष्टं। यद्वा अभ्रति स्थैर्यं गच्छति। अभ्रधातुः अपि कश्चन अस्ति। तत्र अग्रे कथयिष्यति। पश्यन्तु अभ्र वभ्र भ्र बभ्र चर एते कथ्यर्थाः कुत्र भुवादिगणे स्थैर्यं गच्छति। स्थिरमेव भवति सर्वदा। तत् अभ्रं भवति। अभ्रधातोः अच् प्रत्यये सति अपि अभ्रशब्दः सिद्धः भवति। इतोपि व्युत्पत्तिप्रकारः उच्यते। न भ्राजते भ्राजृदीप्तौ नाम न प्रकाशते। स्वस्य तस्य कोऽपि प्रकाशः नास्ति। सूर्यकारणात् प्रकाशः अस्ति अस्मिन् जगति। अतः न नै उपपदे भ्राजधातोः डप् प्रत्ययः अन्येभ्यो दृश्यते इत्यनेन डित्तुसामर्थ्यात् भ्राज इत्यत्र टिलोपः भवति। टिलोपः कः अस्ति आज इति अस्ति। तर्हि न लोपो न यः अभ्र अभ्र अत्रापि सिद्धम्। अभ्रं मेघे च गगने धातुभेदे च काञ्चने इति कः वदति मेदिनीकोशः वदति इति अस्ति अभ्रशब्दविषये। सम्यक् अवगतं खलु बहुविधरीत्या व्युत्पत्तयः याः उक्ताः। तर्हि अग्रिमं शब्दं पश्यामः। महोदय क्षम्यतां। आम्। महोदय अत्र आपो भृश्यन्ति इति विग्रहे हम्म। अन्ततो गत्वा शब्द किं महोदय? अप अपभ्रम। हाँ अभ्रम एकः बकारः मध्ये अतिरिक्तः श्रूयते। आं महोदय, तत्र अपभ्रम इति महोदय। तत्र किमिति अ, अन्ततो गत्वा महोदय शब्द रूपं किम्? अपभ्रम। न न न न अत्र पश्यतु ततः एवम् आगमिष्यति मध्ये ब अब् भ्र अभ्र महोदय न दृश्यते महोदय। फलकेन दृश्यते फलकं दृश्यते। इदानीम् इदानीं दृश्यते महोदय। अभ्र अर्थात् मध्ये एकः बकारः अतिरिक्तः आगमिष्यति। मम सविधे अन्या काचित् व्याख्यायाः टीका अस्ति। तत्र सः लिखति ब्रेकेट् मध्ये अभ्रम् इति पाठे नाम एवमपि पाठः अस्ति। तादृशपाठे स्वीकृते एवं व्युत्पत्तिः स्वीकरणीया। आपो भ्रश्यन्ति अस्मात्। इत्युक्ते अत्र पकारा जष्ट्वेन बत्वं प्राप्नोति। जट्वेन भत्वं प्राप्नोति। अस्तु महोदय। महोदय अत्र महोदय न अपि च भ्रंश अपि च ड नो चेत् न भ्राज ड। अत्र हम्म, महोदय न लोपो नै इत्यनेन न लोप तत्र तत्र न लोपः भवति। पुनश्च डित् सामर्थ्यात् अत्र टी लोपः भवति। आज इति टेः लोपः। हा, भ्राज इत्यत्र आज इति टिः खलु। टी। अत्र द्वयोः मध्ये किं कार्यं प्रथमं? नो चेत् युगपत् कर्तुं शक्नुमः। न लोपः अपि च टी लोपः। हाँ तत्र अष्टाध्यायीक्रमः द्रष्टव्यः। अस्तु। क्रमेण टी हाँ इति चतुर्थपादे, न लोप इति तृतीयपादे, अतः टी लोप हाँ आदौ कृत्वा हाँ तदनन्तरं
न लोपा करणीया। हाँ, द्वयोः अस्तु। बाध्यबाधकभावः तु नास्ति, अतः नास्ति। स्वाध्यायिक्रमम् अनुसरामः। अस्तु। ततः व्योमन् इति अस्ति अग्रे। व्योम, कथयति व्ययति, ज्ञे संवरणे। वट् इस् दिस् संवरणम्? यद्यपि बहवः अर्थाः भवन्ति, परन्तु कदाचित् पर्यायशब्दान् अपि पश्यामः। आवरणं हाँ, आच्छादनं। ढकना। सम्यक्। हाँ, सम्यक्। सीना भी इसने अर्थ लिया, टू हाइड, कवर। अस्तु। हाँ, तर्हि व्ययति अर्थात् आच्छादयति। ओ, तर्हि स्व अस्तित्वेन सर्वमपि आच्छादितम् अस्ति आकाशेन, यद्यपि आकाशं तु स्वयं किमपि नास्ति एव। आद्यनन्त आकाररहित पदार्थविशेषः आकाशः। भवतु। ञे संवरणे इति धातोः नामन् सीमन् व्योमन् इति एकं दीर्घसूत्रमस्ति, गुणादिसूत्रं। तत्र इत्यादिना मन्नन्तं निपातितं, निपातनात् सिद्धं, सिद्धप्रक्रियस्य निर्देशः निपातनं, तावदेव। अग्रे कथयति यद्वा व्यवति तर्हि वि उपसर्गपूर्वकात् अवरक्षणे इति धातोः, तदेव कथयति वि पूर्वात् अवतेर्मनिन्। हम्म, मनिन् प्रत्ययः भवति। का स्थितिः जाता? वि अव मन्, ज्वरत्वर इति ऊठ इत्यूठौ, सवर्णदीर्घः। ज्वरत्वर इत्यनेन ऊठौ, ऊठद्वयं किमर्थमुक्तं पाठभेदः द्रष्टव्यः। क्षणमेकम्। ज्वरत्वर इत्यूठौ, हा, द्विवचनमेव दृश्यते अन्यत्रापि। पश्यन्तु का स्थितिः, का अस्ति अस्माकं सविधे। वि अव अपि च मन्, तर्हि अवस्थाने ऊठ जाता है, ऊठ इत्यस्य ऊ अवशिष्टः, ठकारस्य इति संज्ञा। वि उ मन्, व्यूमन् गुणः, व्योमन् इति शब्दः सिद्धः। द्विवचने ऊठौ इति वक्तव्यस्य का अपेक्षा? एकक्षणम्। ऊठद्वयं वा? कथं? ज्वरत्वर स्त्रीभ्य व्युवामुपधायाश्च इति खलु उच्यते। सवर्णदीर्घमपि वदनस्य नाम ऊठद्वयं किमपि जातमस्ति अत्र, तथा वा? हम्म? तर्हि वि अव मन्, ऊठद्वयं किमर्थं कर्तव्यं भोः? एकक्षणं। सवर्णसार्धातुकार्धाभ्यनेन गुणः। पश्यन्तु, ज्वरत्वर इत्यस्य अर्थं पश्यामः। पश्यन्तु अत्र सूत्रपाठः, सः तु उपधायाः वकारस्य च स्थाने करोति। ज्वर हर स्त्रीव्य विमवाम् उपधायाश्च। पश्यन्तु, ज्वरत्वर स्त्रीवि अव, पश्यन्तु अस्य एषः धातुः अस्ति। मव इत्येतेषामङ्गनं वकारस्य उपधायाश्च स्थाने ऊठ् इत्ययमादेशः भवति। उपौ परतन्नासिकाभ्यनीति। हा, वकारस्य उपधायाश्च। तर्हि अस्माकं सविधे का स्थितिः अस्ति अत्र पश्यन्तु। अहं वदामि, विलिख्य वदामि, स्पष्टकल्पना एका आगच्छति। वि उपसर्गः अस्ति, एवं खलु। तदनन्तरम् अवरक्षणे इति धातुः अस्ति, एवं खलु। तदनन्तरं मन् प्रत्ययः अस्ति, मनिन् एतस्य मन् अवशिष्यते, एवं खलु। तदनन्तरं एषः यः ऊठ अस्ति खलु, तस्य ऊ अवशिष्यते, सः पश्यन्तु इत्यतेषामङ्गानां वकारस्य उपधायाश्च स्थाने। तर्हि वकारः अत्र एषः अस्ति, उपधावर्णः धातोः एषः अस्ति। अतः अस्य सर्वस्य स्थाने अपि एकः एव खलु ऊठ भवति। ऊठद्वयं कुतः? तदनन्तरं वि उ इति मेलनेन व्यू इति जायते, एवं व्यू मन्। तदनन्तरं गुणं कुर्मः।
व्यू इति ऊकारस्थाने ओकारं कुर्मः। अतः व्योमन् इति शब्दः सिद्धः खलु। ऊठद्वयं कस्य स्थाने कुर्वन् अस्ति एषः व्याख्याता? पुनः सवर्णदीर्घं कुर्वन् अस्ति ऊठद्वयं कृत्वा। अच्छा, ऊठद्वयं कृतं चेत् कस्य स्थाने ऊठद्वयं करणीयम्? अवस्थाने तु अवगम्यते। वि स्थाने करणीयं वा? वि कुत्र पठितः अस्ति अत्र सूत्रे? कुत्रापि न पठितः अस्ति। अतः व्याख्याता भ्रान्तः वा, वयं भ्रान्ताः वा, उभयोः एकमेव कार्यं स्यात् इति अहं चिन्तयामि। अग्रे भवन्तः सुधियः श्रोतारः अपि वदन्तु। महोदय वदामि। आं वदतु। महोदय, भैमी व्याख्याने एवं दत्तं महोदय, केचित् एवं मन्यन्ते हम्म। अकारस्य स्थाने अपि पृथक्तया ऊट् कृतः, अपि च वकारस्य स्थाने अपि पृथक्तया ऊट् कृतः, द्वयोः मिलित्वा स्वरं दीर्घं कृत्वा एकम् एव दीर्घ उकार प्राप्तः। तस्य प्रयोजनं किम्? प्रयोजनं न महोदय, केचन एवं मन्यन्ते, किमपि प्रयोजनं नास्ति। एकक्षणं तर्हि तु अत्र प्रौढव्याख्या अपि द्रष्टव्या। अत्र आयान्तु, पश्यन्तु। बालमनोरमाकार येषाम् उपधावकारयोः ऊठ् एकवचनम् अस्ति। अच्छा, बालमनोरमा तु नास्ति एव तत्त्वबोधिनी। अत्र वृत्तौ जलादुनीति इत्युक्ते तत्र किङिति नानुवर्तते इति अवतेस्तु नीति ज्वरदुरिते उपधाकारे ऊठिगुणे च कृते मन् प्रत्यटिलोपे च ओम् इति सिद्ध्यति। ज्वरेरुदाहरणं कपि जूः झलादु तु जूर्तिजूर्णान्तु मवमोह ईट राल्लोपछोडनं एव काशिकाया व्याख्यानानि पश्यामः। अस्तु, एकवारं न्यासः किं कथयति? उधायास्तु न सिद्ध्यति जलदरयोः कस्मात् ऐसे उठा भवितव्यम्। ततः महाभाष्यमेव गच्छामः, नास्ति महाभाष्यम्। अस्तु, एकवारं पदमञ्जरीं पश्यामः। पदमञ्जरी व्यर्थं खलु। इनके सभी उदाहरण देख लीजिए भैया यहाँ पर। इनमें दो ऊंट लाकर क्या ऐसी स्थिति किसी उदाहरण में बन रही है जहां पर दो ऊंट चाहिए? प्रायः न वक्तुं शक्यते इति चिन्तयामि। द्वयोः ऊठोः अपेक्षा का अस्ति? परन्तु वकारस्य उपधायाश्च स्थाने स्थानिद्वयम् आदेशः एकः एव भवितुं नार्हति वा? अथवा वकारस्य स्थाने पृथक् ऊठ उपधायाः स्थाने अपरम् ऊठ। तथा चेत् वकारोपधयोः स्थाने तथा नास्ति। एवं चग्रहणेन अपि उभयोः स्थाने युगपत् ऊठ कृतश्चेत् का समस्या? तर्हि अस्तु। परन्तु यदि युगपत् ऊठ कृतः तर्हि कापि समस्या स्यात्। अतः एव एषः भानुदीक्षितः तथा लिखन् अस्ति इति भाति। स्थानिद्वये एकस्य आदेशस्य प्रवृत्तिः भवितुमर्हति विधानसामर्थ्यात् इति अहं चिन्तयामि। वकारस्य उपधायाश्च हा प्रायः सम्यगेव वदति वा इति। वकारस्य उपधायाश्च यथा उदाहरणाय ज्वर इति धातुं स्वीकुर्मः। अत्र वकारः पूर्वमस्ति, उपधा पश्चात् अस्ति। अकाररूपः उपधा पश्चात् अस्ति हा तर्हि तत्रापि क्लेशः नास्ति। वकार अकारयोः स्थाने अत्रापि युगपत् भवतु जूः जुरौ जुरः इति उदाहरणानि आगमिष्यन्ति खलु। तूः तुरौ तुरः इत्यादीनि उदाहरणानि आगमिष्यन्ति खलु। कः क्लेशः? अतः ऊठद्वयं का जो फंडा है ये कुछ गले नहीं उतर रहा है। तथापि इतोपि भवितुमर्हति किमपि न न ज्ञायते दृष्टं सद्यः भवतु तर्हि ऊठद्वयमादाय एतद् व्याख्यातुः मतेन ऊठ ऊठद्वयमादाय सवर्णदीर्घं कृत्वा ततः प्रकृतिगुणं विधाय व्योमन् इति शब्दः सिद्धः भवति इति एतस्य मतानुसारं भवतु। सम्यक्।
ऊठद्वयस्य दृढं प्रयोजनं तु अन्वेष्टव्यम् इति एतावदेव उक्त्वा सद्यः अग्रे गच्छामः। सम्यक्। महोदय क्षम्यतां महोदय, अत्र मनिनिति प्रत्यय कर्तृ अर्थः। आम् आम्। अ- अपि च अत्र व्ययति कम व्ययति व्यवति कम व्यवति कथम विवक्षा। हाँ, ये संवर्णे अर्थात् आच्छादयति। आकाशेन सर्वं खलु इदम् आच्छादितम् अस्ति। वयं सर्वेपि आकाशस्य मध्ये स्मः। अस्माकम् अदृश्यं निराकारम् आकाररहितं सर्वव्यापकम् एकम् आवरणम् अस्ति, यस्य नाम आकाशम् अस्ति। एवं संगतिः करणीया स्यात्। अपि च किमुक्तं व्यवति विशेषेण रक्षति। रक्षां कस्य करोति? आकाशं करोति एव खलु। इदानीम् अस्माकं शरीरस्य निर्माणे आकाशमपि हेतुः। वस्तुतः यत्किमपि जायमानम् अस्ति अस्मिन् लोके केवलं रक्षा एव न, संहरणमपि। तत्र आकाशमपि कारणीभूतमस्ति। आकाशं यदि न स्यात् तर्हि वयं श्वासं स्वीकर्तुं शक्नुमः वा? न। किमर्थं न? यत् आकाशं यदि नास्ति इति कोऽपि वदेत् तर्हि आकाशस्थाने अन्यत् किमपि स्यात् खलु। आकाशं यदि न स्यात् तदापि वयं जीवितुं शक्नुमः इति कोऽपि यदि वदति तर्हि आकाशं यदि नास्ति तर्हि आकाशस्थाने किम् इति प्रश्नः तिष्ठति खलु। तर्हि आकाशस्थाने आकाशव्यतिरिक्तः पदार्थः कश्चन उत्पद्येत। स च स्थूलः एव भवेत्। यदि सूक्ष्मः स्यात् तर्हि तु आकाशेन तस्य अभेदः स्यात्। यदि स्थूलः स्यात् तर्हि वयं सर्वाः क्रियाः अस्मिन् जीवने कथं कुर्यामः? न शक्येत शक्येरन् ताः न शक्यन्ते ताः क्रियाः कर्तुम्। अतः अनया दृष्ट्या रक्षकः अपि सः आकाशः अस्ति इत्यपि वक्तुं शक्यते। अपि च वस्तुतः आकाशस्य तुलना निदर्शनं साक्षात् आकाशस्य कृते ईश्वरं तु नोक्तमस्ति, परन्तु निदर्शनम् अस्ति यजुर्वेदे अन्तिमे मन्त्रे। ईशावास्योपनिषदः अन्तिममन्त्रः अथवा यजुर्वेदस्य 24 अध्यायस्य अन्तिमः मन्त्रः। यो सावादित्ये पुरुषः सोऽसावहम् ॐ खं ब्रह्म इत्युक्तम्। There is one unique definition of the Om. What is this Om? Om खम ब्रह्म। कहते हैं ये ओम उस पदार्थ का नाम है जो ख ख अर्थात आकाश, आकाश की तरह जो व्यापक है। कौन? ब्रह्म। अतः वेदे ब्रह्मणः आकारः स्वरूपं कीदृशं तादृशं यथा आकाशस्य। आकाशस्य किमपि आकारं स्वरूपं वक्तुं शक्नुमः वा? न शक्नुमः। अनुभवः तु भवति, अनुभवितुं शक्नुमः। तद्वद् ब्रह्मणः अपि अनुभवः भवति। अतः ईश्वरबोधनाय अपि आकाशशब्दस्य आश्रयः स्वीकृतः अस्ति। लक्षणया यदि खशब्दः आकाशशब्दः ईश्वरवाचकः स्वीकृतश्चेदपि सः रक्षकः भवति इति लोके प्रविश्य कल्पनां कुर्वन् अस्मि। अतः कथञ्चित् सङ्गतिः करणीया। यदि साक्षात् प्रकृतिप्रत्यययोः अर्थः स्वीकरणीयः। अपि च वि उपसर्गस्य कदाचित् विरुद्धार्थोऽपि भवति। विशेषेण अवति हम्म, इति व्यवति, विगतेन अवति इति व्यवति, नाम विरुद्धार्थोऽपि भवति कदाचित्। योगः वियोगः, योगः जोडनात्, वियोगः पृथक्करणम्। अतः कदाचित् विरुद्धार्थः अपि अत्र स्यात्। तत्सङ्गत्यनुसारं द्रष्टव्यम् इति। सम्यक्। अस्तु महोदय, धन्यवादः। पुष्करशब्दादारभ्य अग्रिमकक्षायां पठामः। अद्यतनसमयः अस्माकं सम्पन्नः। चिन्ता मास्तु, मन्दं मन्दं पठिष्यामः। एषः श्लोकः इतोपि चलति। एतावत् चर्चिते भागे भवतां कश्चन प्रश्नश्चेत् वदन्तु।
ऊठविषये किमपि दृढं प्रयोजनं यदि भवन्तः स्वाध्यायसमये प्राप्नुवन्ति मामपि सूचयन्तु। महोदयः समूहे यान् प्रश्नान् पृष्टवान् अस्ति अथवा किमपि तत्र विषयं स्थापितवान् अस्ति, अहं तद् द्रक्ष्यामि, तत्र प्रतिस्पन्दं करिष्यामि। तर्हि मङ्गलं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च प्रथमकाण्डस्य व्योमवर्गस्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नः। प्रथमस्य श्लोकस्य केचन शब्दाः एव अस्माभिः अत्र पठिताः, अवशिष्टान् शब्दान् अग्रिमे पाठे पठिष्यामः। नमो नमः। शुभदिनं सर्वेषां शुभं भूयात्। धन्यवाद।